श्रीदुर्गा सप्तशती सप्तमोऽध्यायः ध्यानम्। ॐ ध्यायेयं रत्नपीठे सुखकलपठितं शृण्वतीं श्यामलाङ्गीम्। ॐ ध्यायेयं रत्नपीठे सुखकलपठितं शृण्वतीं श्यामलाङ्गीम्। न्यस्तैकाङ्घ्रिं सरोजे शशिसकलधरां वल्लकीं वादयन्तीं। न्यस्तैकाङ्घ्रिं सरोजे शशिसकलधरां वल्लकीं वादयन्तीं। कल्हाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां। कल्हाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां। मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिभालां। मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिभालां। ॐ नमः चण्डिकायै। ॐ नमः चण्डिकायै। ॐ ऋषिरुवाच। ॐ ऋषिरुवाच। आज्ञप्तास्ते ततो दैत्यास्। आज्ञप्तास्ते ततो दैत्यास्। चण्डमुण्डपुरोगमाः। चण्डमुण्डपुरोगमाः। चतुरङ्गबलोपेता। चतुरङ्गबलोपेता। ययुरभ्युद्यतायुधाः। ययुरभ्युद्यतायुधाः। ददृशुस्ते ततो देवी। ददृशुस्ते ततो देवी। निषद्धासां व्यवस्थितां। निषद्धासां व्यवस्थितां। सिंहस्योपरि शैलेन्द्र। सिंहस्योपरि शैलेन्द्र। शृङ्गे महति काञ्चने। शृङ्गे महति काञ्चने। ते दृष्ट्वा तां समादातु। ते दृष्ट्वा तां समादातु। मुद्यमं चक्रुरुद्यता। मुद्यमं चक्रुरुद्यता। आकृष्टचापासिधरास्। आकृष्टचापासिधरास्। तथान्ये तत्समीपगाः। तथान्ये तत्समीपगाः। ततः कोपं चकारोचै। ततः कोपं चकारोचै। रम्भिका तानरीन् प्रति। रम्भिका तानरीन् प्रति। कोपेन चास्यावदनम्। कोपेन चास्यावदनम्। मषीवर्णमभूत्तदा। मषीवर्णमभूत्तदा। भ्रुकुटीकुटिलात् तस्या। भ्रुकुटीकुटिलात् तस्या। ललाटफलकादृतम्। ललाटफलकादृतम्। कालीकरालवदना। कालीकरालवदना। विनिष्क्रान्तासिपासिनी। विनिष्क्रान्तासिपासिनी। विचित्रखट्वाङ्गधरा। विचित्रखट्वाङ्गधरा। नरमाला विभूषणा। नरमाला विभूषणा। द्वीपि चर्मपरिधाना। द्वीपि चर्मपरिधाना। शुष्कमांसातिभैरवा। शुष्कमांसातिभैरवा। अतिविस्तारवदना। अतिविस्तारवदना। जिह्वा ललनभीषणा। जिह्वा ललनभीषणा। निमग्ना रक्तनयना। निमग्ना रक्तनयना। नादापूरितदिङ्मुखा। नादापूरितदिङ्मुखा। सा वेगेनाभिपतिता। सा वेगेनाभिपतिता। घातयन्ती महासुरान्। घातयन्ती महासुरान्। सैन्ये तत्र सुरारीणाम्। सैन्ये तत्र सुरारीणाम्। अभक्षयत तद्बलम्। अभक्षयत तद्बलम्। पार्ष्णिग्राहाङ्कुशग्राह्यो। पार्ष्णिग्राहाङ्कुशग्राह्यो। दघण्टा समन्वितान्। दघण्टा समन्वितान्। समादायैकहस्तेन। समादायैकहस्तेन। मुखे चिक्षेपवारणान्। मुखे चिक्षेपवारणान्। तथैव योधं तुरगै। तथैव योधं तुरगै। रथं सारथिना सह। रथं सारथिना सह। निक्षिप्य वक्त्रे दशनैश्। निक्षिप्य वक्त्रे दशनैश्। चर्वयन्त्यतिभैरवम्। चर्वयन्त्यतिभैरवम्। एकं जग्राह केशेषु। एकं जग्राह केशेषु। ग्रीवायामथ चापरम्। ग्रीवायामथ चापरम्। पादेनाक्रम्य चैवान्य। पादेनाक्रम्य चैवान्य। मुरसान्यमपोथयत्। मुरसान्यमपोथयत्। तैरमुक्तानि च शस्त्राणि। तैर्मुक्तानि च शस्त्राणि। महाअस्त्राण्यभिमन्त्रितम्।
महास्त्राणि तथासुरैः महास्त्राणि तथासुरैः मुखेन जग्राहरुषा मुखेन जग्राहरुषा दशनैर्मतिथान्यपि दशनैर्मतिथान्यपि बलिनां तद्बलं सर्वं बलिनां तद्बलं सर्वम् असुराणां दुरात्मना असुराणां दुरात्मनां ममर्दा भक्षयच्चान्या भक्षयच्चान्या नन्याश्चात्ताडयत्तथा नन्याश्चात्ताडयत्तथा असिना निहताः केचित् असिना निहताः केचित् केचित् खट्वाङ्गताडिताः केचित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरा जगमुर्विनाशमसुरा दन्ताग्राभिहतास्तथा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वं क्षणेन तद्बलं सर्वम् असुराणां निपातितम् असुराणां निपातितम् दृष्ट्वा चण्डोऽभिरुद्राव दृष्ट्वा चण्डोऽभिरुद्राव तां कालीमतिभीषणाम् तां कालीमतिभीषणाम् सर्वर्षैर्महाभीमैर् सर्ववर्षैर्महाभीमैर् भीमाक्षीं तां महासुरः भीमाक्षीर्तां महासुरः छादयामास चक्रैश्च छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि तानि चक्राण्यनेकानि विषमानानि तन्मुखम् विषमानानि तन्मुखम् बभुर्यथार्कबिम्बानि बभूर्यथार्कबिम्बानि सुबहूनि घनोदरम् सुबहूनि घनोदरम् ततो जहासातिरुषा ततो जहासातिरुषा भीमं भैरवनादिनी भीमं भैरवनादिनी काली करालवक्त्रान्तर् कालीकरालवक्त्रान्तर् दुर्दर्श दशनोज्ज्वला दुर्दर्शनोज्ज्वला उत्थाय च महान् सिंहम् उत्थाय च महासिंहम् देवी चण्डमधावत देवी चण्डमधावत गृहीत्वा चास्य केशेषु गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिन शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽभ्यधावत्ताम् अधमुण्डो व्यधावत्ताम् दृष्ट्वा चण्डं निपातितम् दृष्ट्वा चण्डं निपातितम् तमप्यपातयद्भूमौ तमप्यपातमद्भूमौ सा खड्गाभिहतं रुषा सा खड्गाभिहतं रुषा हतशेषं ततः सैन्यम् हतशेषं तथा सैन्यम् दृष्ट्वा चण्डं निपातितम् दृष्ट्वा चण्डं निपातितम् मुण्डं च सुमहावीर्यम् मुण्डं च सुमहावीर्यम् दिशो भेजे भयातुरम् दिशो भेजे भयातुरम् शिरश्चण्डस्य काली च शिरश्चण्डश्च कालीश्च गृहीत्वा मुण्डमेव च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहास प्रचण्डाट्टहास मिश्रमभेत्य चण्डिका मिश्रमवेद्य चण्डिका मया तवात्रोपहृतौ मया तवात्रोपहृतौ चण्डमुण्डौ महापशु चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भम् युद्धयज्ञे स्वयं शुम्भम् निशुम्भं चाहनिष्यसि निशुम्भं च हनिष्यसि ऋषिरुवाच ऋषिरुवाच तावानीतौ ततो दृष्ट्वा तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी उवाच कालीं कल्याणी ललितं चण्डिकावचः ललितं चण्डिकावचः यस्माच्चण्डं च मुण्डं च यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागत गृहीत्वा तमुपागता चामुण्डेति ततो लोके चामुण्डेति ततो लोके ख्याता देवी भविष्यसि ख्याता देवी भविष्यसि ॐ श्रीमार्कण्डेय पुराणे सावर्णिके मनवन्तरे देवी माहात्म्ये चण्डमुण्डवधो नाम सप्तमोऽध्यायः। श्रीजगदम्बार्पणमस्तु।